प्राप्तवाप्याप्तसिद्ध्यर्थं देहे गृहस्य सर्वमङ्गलप्राप्तवाप्याप्तसिद्ध्यर्थम् उद्योगस्थिर अभिवृद्धिप्राप्तवाप्याप्तसिद्ध्यर्थं रुक्मिणी सत्यभामागोदासमेत नवनीतकृष्णस्वामिनः पादारविन्दयोः कमलारविन्दयोः अष्टोत्तरशतदिव्यनामार्चनं करिष्येन्मा। ॐ श्री अष्टाविंशतेः विष्णुसहस्रनामार्चनं करिष्येन्मा। ॐ श्री विश्वस्मै नमः, विष्णवे नमः, ॐ वषट्कराय नमः, भूतभव्यप्रभुवे नमः, ॐ भूतकृते नमः, ॐ भूतप्रदे नमः, ॐ भावाय नमः, भूतात्मने नमः, ॐ भूतवाहाय नमः, भूतात्मने नमः, परमात्मने नमः, ॐ मुक्तानां परमाध्याय नमः, अभ्याय नमः, पुरुषाय नमः, ॐ क्षेत्रज्ञाय नमः, अक्षराय नमः, योगाय नमः, योगकृतां नेत्राय नमः, ॐ प्रधानपुरुषेश्वराय नमः, ॐ नारसिंहवृषे नमः, ॐ श्रीमते नमः, ॐ सौम्याय नमः, ॐ हिरण्मयी नमः, ॐ भास्करकृते नमः, ॐ महदाराय नमः, मुनीश्वर्याय नमः, ॐ सर्वस्मै नमः, सर्वाय नमः, भूतादे नमः, नित्य अभ्याय नमः, ॐ पुरुषाय नमः, ॐ सम्भवाय नमः, भर्त्रे नमः, प्रभुवे नमः, ॐ ईश्वराय नमः, ॐ स्वयंभुवे नमः, सम्भवे नमः, ॐ आदित्याय नमः, विश्वराक्षाय नमः, महासुनानादात्रे दात्रे नमः, ॐ धादुत्तमाय नमः, अप्रमेयाय नमः, ॐ ऋषिकेशाय नमः, ॐ पद्मनाभाय नमः, अमरप्रभुवे नमः, विश्वकर्मणे नमः, मणे नमः, द्रवष्टाय नमः, स्तविष्टाय नमः, ॐ अक्राय नमः, ॐ शाश्वताय नमः, कृष्णाय नमः, ॐ लोहिताक्षाय नमः, प्रवर्तनाय नमः, प्रबुधाय नमः, त्रिगुणात्मने नमः, नमः, मङ्गलां परस्मै नमः, ईशानाय नमः, ॐ प्राणदाय नमः, प्राणाय नमः, ॐ ज्येष्ठाय नमः, श्रेष्ठाय नमः, प्रजापते नमः, हिरण्यगर्भाय नमः, ॐ भूगर्भाय नमः, माधवाय नमः, मधुसूदनाय नमः, क्रमाय नमः, तन्मणे नमः, ॐ मेधाविने नमः, क्रमाय नमः, क्रमाय नमः, अनुत्तमाय नमः, दुराध्यक्षाय नमः, हृदवे नमः, आत्मदे नमः, श्रेषाय नमः, सनाय नमः, समने नमः, विश्वे प्रजाभाय नमः, हने नमः, संवत्सराय नमः, व्यालाय नमः, प्रवत्याय नमः, ॐ प्रत्याय नमः, सर्वदर्शाय नमः, जाय नमः, सर्वेश्वराय नमः, सदय नमः, सदाय नमः, सर्वद अच्युताय नमः, वृषाभाक्षाय नमः, मयात्म सर्वगुणस्थितवसमनसे नमः, ॐ सत्याय नमः, समात्मने समिताय नमः, मोघाय नमः, मुररीगाक्षाय नमः, वृषाकृते नमः, रुद्राय नमः, ॐ वयीसरसे नमः, पप्रवे नमः, शशिश्रवसे नमः, ॐ वरोरहाय नमः, महादवसे नमः, ॐ सर्वगाय नमः, सर्वद्भान्वय नमः, स्वक्षेणाय नमः, जनात्माय नमः, वेत्याय नमः, विद्याय नमः, ॐ अभ्यङ्गाय नमः, वेदविदे नमः, ॐ वेदविदे नमः, कविये नमः, लोकाध्यक्षाय नमः, सुराध्यक्षाय नमः, धर्माध्यक्षाय नमः, कदाकवि चतुर्मूर्तये नमः, चतुर्बाह चतुर्व्यूहाय नमः, चतुर्दंष्टाय नमः, ॐ चतुर्भुषाय नमः, प्राजिष्णे भूषणाय नमः, भोक्त्रे नमः, ॐ सहिष्णवे नमः, जगदिराय नमः, मनगाय नमः, विषयाय नमः, जयाय नमः, सत्य विश्वयोने पुनर्वसे नमः, महेन्द्राय नमः, भामनाय नमः, तामसवाय नमः, मोहाय नमः, सुशयाय नमः, उजिताय नमः, अधीन्द्राय नमः, सघाय नमः, सघाय नमः, तदात्मने नमः, ॐ नियमाय नमः, यमाय नमः, वेत्याय नमः, वैत्याय नमः, ॐ सदायोगिने नमः, विरग्ने नमः, माधवे नमः, माधवे नमः, ॐ अधीन्द्रियाय नमः, महामायाय नमः, महासहाय नमः, महाबाहाय महावीर्याय नमः, महाशक्त्याय नमः, महात्युदे ननदेव श्रीमदे नमः, मयात्मने नमः, महेश्वासाय नमः, महेत्पत्रे नमः, श्रीनिवासाय नमः, सदानन्दे अनुरुक्ताय नमः, ॐ सुरान्दाय नमः, गोविन्दाय नमः, गोविन्दामदे नमः, महर्षे ब्रह्माय नमः, हंसाय नमः, सुवर्णाय नमः, जोगोत्तम निरन्यन भाय नमः, सुदब्जय नमः, पद्मनाभाय नमः, ॐ प्रजापतये नमः, ॐ अमृत्यवे नमः, सर्वत्र आशाय नमः, ॐ सिंहाय नमः, सन्दात्रे नमः, सन्निधे नमः, स्त्राय नमः, जाय नमः, ॐ दुर्मश्नाय नमः, शास्त्राय नमः, सुरात्रे नमः, सुरारिक् नमः, गुरुगुरुवाय नमः, धाम्ने नमः, सत्याय नमः, सत्यपराक्रमाय नमः, ॐ निमिषाय नमः, निमिषाय नमः, शक्मने नमः, वाशस्पद्वारधने नमः, क्रण्यं कामने नमः, श्रीमदे नमः, ॐ न्यायाय नमः, नेत्राय नमः, समराय सहस्रमुक्ताय नमः, विश्वात्मने नमः, ॐ सहस्रपदे नमः, आवर्तने निवृत्तात्मने नमः, संशयत्वने नमः, अहसंवर्ताय नमः, अग्नये नमः, नीलाय नमः, धरणिधराय नमः, सुप्रसन्नाय प्रसन्नात्मने नमः, विश्वभवे नमः, विभवे नमः, सत्कृत्वे नमः, ॐ सत्कृतवे नमः, साधवे नमः, जहनवे नमः, ॐ नारायणाय नमः, ॐ हराय नमः, ॐ शङ्खेयाय नमः, प्रमेयाय नमः, शिष्टाय नमः, ॐ इष्टकृते नमः, सुशीयाय नमः, सिद्धार्थे सिद्धिसङ्कल्पाय नमः, ॐ सिद्धिसाधनाय नमः, सिद्धिदाय नमः, सिद्धिसाधनाय नमः, ॐ वृषाभिने नमः, वृषभाय नमः, विष्णवे नमः, ॐ वृषपर्वणे नमः, वृषोदराय नमः, वर्तनाय नमः, वर्तमानाय नमः, ॐ श्रुतिसागराय नमः, सुभुजाय नमः, उत्तराय नमः, आत्मने नमः, महेन्द्राय नमः, वसुदेवाय नमः, ॐ नैकरूपाय नमः, बृहद्रूपाय नमः, सुभिष्टाय सुभिविष्टाय नमः, ॐ प्रकाशनाय नमः, ओजस्तेजोत्तराय नमः, ॐ प्रकाशात्मने प्रदापनाय नमः, ॐ रुद्राय नमः, अष्टाक्षराय नमः, अन्ध्राय नमः, चन्द्रांशुवे नमः, स्कृते नमः, ॐ अमृतां सुद्भाय नमः, भानवे नमः, शशबिन्दवे नमः, शेषाय नमः, औषधाय नमः, जगच्चेदवे सत्यधर्म पराक्रमाय नमः, ॐ भूतभव्यवन्नादाय नमः, भवनाय नमः, ॐ भावनाय नमः, मन्नाय नमः, कामकृते नमः, ॐ कामकृते नमः, कामाय नमः, कामप्रदाय नमः, प्रभवे नमः, उपाधिकृते नमः, उपावर्तनाय नमः, ॐ नैकमायाय नमः, महासनाय नमः, तुलस्याय नमः, व्याप्तरूपाय नमः, सस्यानन्दजय नमः, ॐ इष्टाय नमः, शिष्टेष्टाय नमः, ॐ श्रीगण्डिने नमः, नैषाय नमः, शाय नमः, क्रोधकृते नमः, ॐ क्रोधकर्त्रे नमः, महीतर महीधराय नमः अच्युताय नमः प्रदिताय नमः प्राणाय नमः प्राणदाय नमः वासवाय अभाम नित्याय नमः अधिष्ठानाय नमः प्रमत्याय नमः बुधिष्ठाय नमः स्कन्दाय नमः स्कन्दधराय नमः दुर्याय नमः वरदाय नमः वायुवाहनाय नमः वासुदेवाय नमः बृहत्पादाय नमः आदित्याय नमः पुरन्दराय नमः शोभाय नमः मदाय नमः दाराय नमः धारणाय नमः शूराय नमः शौरये नमः वं शनेश्वराय नमः अनुकूलाय नमः सदावर्तिने नमः वं पद्मिने नमः पद्मने अभयक्षाय नमः पद्मनाभाय नमः अरविन्दाक्षाय नमः आत्मकर्मणे नमः शरप्रदे नमः अत्ये नमः वं वृद्धाय नमः दात्मने नमः महाक्षाय नमः गतपुरुषाय नमः वं अतुलाय नमः सर्वाय नमः भीमाय नमः समख्याय नमः महाप्रभवे सर्वलक्षण लक्षण्याय नमः लक्ष्मीवदे नमः वं समिख्याय नमः वं अक्षराय नमः रुद्राय नमः आसाय नमः जराय दामोदराय नमः सहाय नमः वं महीधराय नमः महावाय वेगवे नमः दासनाय नमः उत्पवाय नमः शोभनाय नमः वं देवाय नमः श्रीगर्भाय नमः परमेश्वराय नमः कर्णाय नमः कारणाय नमः कर्त्राय नमः विकर्त्राय नमः वं गहनाय नमः गुहनाय नमः व्यवस्थानाय नमः स्थानाय नमः स्थानदाय नमः प्रभाय नमः परत्राय नमः परोष्ठाय नमः दुष्टाय नमः पुष्टाय नमः स्वेक्षाय नमः वं वीरमाय नमः वीरामाय नमः रामाय नमः विरजाय नमः माखाय नमः नेयाय नमः वं नयाय नमः मनयाय नमः वीराय नमः शक्तिदां श्रेष्ठाय नमः धर्माय धर्मोत्तमाय नमः वं वैकुण्ठाय नमः पुरुषाय नमः प्राणाय नमः प्राणदाय नमः प्राणवाय नमः प्रणप्ताय नमः हिरण्यगर्भाय नमः सत्कृत्याय नमः वं व्याप्ताय नमः वायवे नमः अयोध्याय नमः वं ऋतवे नमः सुदर्शनाय नमः कालाय नमः परमेष्ठिने परिक्राय उग्राय नमः संवत्सराय नमः दक्षिणाय नमः वं विश्रमाय नमः सुदक्षिणाय नमः विस्ताराय नमः स्थावरस्थाय नमः प्रमाणाय नमः बीज अभ्याय नमः अर्थाय नमः वं अनर्थाय नमः महाघोषाय नमः महाभोगाय नमः वं महाधनाय नमः निर्भिन्नाय नमः वं श्रेष्ठाय नमः भुवे नमः धनुपाय नमः नक्षत्रनेम्ने नमः नक्षत्रिणे नमः वं क्षमाय नमः क्षामाय नमः समिख्यानाय नमः अघ्याय नमः अघ्याय नमः अघ्याय नमः गदवे नमः वं सत्राय नमः स्थानते नमः सर्वदर्शिने नमः भूतात्मने नमः वं सर्वज्ञाय नमः ज्ञानोत्तमाय नमः सुहृदाय नमः सुमुखाय नमः सूक्ष्माय नमः सुगोक्षाय नमः सुहृदाय नमः सुहृदाय नमः मनोहराय नमः जलक्रोधाय नमः वीरभावे उदारहाय नमः वं विदारायणाय नमः वं स्वापनाय नमः सुवसाय नमः वं व्यापिने नमः ऐकात्मने नमः ऐककर्मकर्मवत्सलाय नमः वत्सलाय नमः वत्सलाय नमः वं रत्नगर्भाय नमः वं धनेश्वराय नमः दर्पकृते नमः दर्पकृते नमः वं धर्मिणे नमः वं सदे नमः सदे नमः अक्षराय नमः अक्षराय नमः विद्यात्रे नमः सहस्रांशु दात्मे दक्षिणे नमः करस्थिने नमः स्वस्तिदाय नमः सिंहाय नमः वं भूतमहेश्वराय नमः वं आदिदेवाय नमः वं देवप्रदे नमः पुत्राय नमः गोपे नमः वं ज्ञानोत्तमाय नमः पुरन्दराय नमः सर्वप्रदे भोक्त्रे नमः वं कबीन्द्राय नमः पूरि दक्षिणाय नमः सोमाय नमः वं अमृताभाय नमः वं सोमाय नमः पुरुषे नमः पुरुषोत्तमाय नमः विनयाय नमः वं जयाय नमः सत्यसन्धाय नमः दासराय नमः वं विनयदाक्षिणे नमः वृन्दाय नमः अमृतविक्रमाय नमः वं अम्बोनिधये नमः आनन्दात्मने नमः महादिशाय नमः अन्तकाय नमः वंशाय नमः मार्षाय नमः स्वाभाय नमः जदामित्राय नमः प्रमोदनाय नमः वं आनन्दाय नमः नन्दाय नमः नन्दाय नमः वं सत्यधर्मिणे नमः त्रिविक्रमाय नमः महर्षिये नमः कपिलाचार्याय नमः वं कृतज्ञाय नमः मेदनीपदे नमः वं त्रिसाध्यक्षाय नमः महाशृङ्गे नमः गदागदे नमः महावरागाय नमः गोविन्दाय नमः वं सुषेणाय नमः गहनाङ्गते नमः कपिलाय नमः गुप्ताय नमः वं गहनाय नमः गुप्ताय नमः चक्रधराय नमः स्वाङ्गाय नमः अजिताय नमः कृष्णाय नमः वं दृढाय नमः अच्युताय नमः वं वर्णाय नमः वारुणाय नमः वृषाय नमः सुराक्षाय नमः महामनसे नमः भगवत्ने नमः वं भगवत्ने नमः वं आनन्दिने नमः मनमाने हलायुधाय नमः आदित्याय नमः वं ज्योतिरात्याय नमः श्रेष्ठ नमः सत्तमाय नमः वं सुधन्नवे कण्डपरशुवे नमः धारुणाय नमः वं श्रवणप्रदाय नमः वं त्रप्रसे नमः सर्वव्यासाय नमः शब्दे नमः वं अयोनिछाय नमः त्रिसाम्ने नमः सामगाय नमः साम्ने नमः निर्वाणाय नमः वैष्णविषाय नमः सन्न्यासप्रदाय समाय नमः शान्ताय नमः वं निष्ठाय नमः शान्तये नमः वं परायणाय नमः सुगंगाय नमः शान्तिदाय नमः वं श्रेष्ठाय नमः कुमुदाय नमः कुलेशाय नमः गोविदाय गोपुत्राय गोपुत्राय नमः वृषावक्षाय वृषप्रियाय नमः निवृह्णाय नमः उदात्मने संक्षेत्राय नमः वं क्षेमकृते नमः श्रीवासाय नमः श्रीवत्साक्षसे नमः श्रीवासाय नमः श्रीपदये नमः वं श्रीपताम्बराय नमः श्रीधराय नमः श्रीनिवासाय नमः वं श्रीपावनाय नमः श्रीधराय नमः श्रेय श्रीमदे नमः वं लोकाध्यक्षाय नमः स्वक्षाय नमः शृङ्गाय नमः सदानन्दिने नमः ज्योतिर्गणेश्वराय नमः जिदात्मने नमः वं सत्कृत्रे नमः छिन्नसंशयाय नमः उदीर्णाय नमः वं सर्वरक्षिषे नमः निशाय नमः शाश्वतस्य भूषणाय भूषणाय बुधे नमः शोभनाय शोभनाशनाय नमः वं अर्चिष्मदे नमः कुम्भाय नमः विशिदात्मने विशोधनाय नमः निरुद्धाय नमः प्रमत्याय नमः प्रत्युम्नाय नमः कालनिमित्त वीराय नमः सौराय नमः सूरजनेश्वर त्रिलोकेशाय नमः केशवाय नमः केशज्ञाय नमः हरिये नमः कामदेवाय नमः कामबालाय नमः कामिने नमः गान्धाय नमः कृदागमाय नमः हरिदेव विष्णवे नमः वीराय नमः नन्दाय नमः धनन्याय ब्रह्मण्याय नमः। ब्रह्मणे नमः ओं ब्रह्मणे नमः ब्रह्मज्ञाय नमः ब्रह्मविदे नमः ब्रह्मणे नमः ब्रह्मज्ञाय नमः ब्रह्मणप्रियाय महाकर्मण्ये महातेजसाय नमः ओं महोरगाय नमः ओं महाकृतवे महाग्ने नमः ओं महाविषय नमः स्तभ्याय नमः ओं स्तवप्रियाय नमः स्तोत्राय नमः स्तुतये नमः स्तोत्राय नमः गणप्रियाय नमः पूर्णाय नमः पुरेत्रे नमः पुण्याय नमः पुण्यकृते नमः ओं अनामयाय नमः ओं मनोजवाय नमः तित्रवसप्रदाय नमः वासुदेवाय नमः वशवे नमः सुमनसे नमः विषाय नमः विषाय नमः सत्कृतये नमः सत्कीर्तने नमः ओं सत्ताय नमः सद्भूताय नमः ओं सत्परायणाय नमः शूरसेनाय नमः यदुश्रेष्ठाय नमः श्रीनिवासाय नमः सुयावासाय नमः भूदावासाय नमः वासुदेवाय नमः ओं सर्वासुनिलयाय नमः अनलाय नमः दर्पकृते नमः दर्पते नमः दर्पते नमः उत्तराय नमः पराजिताय नमः ओं विश्वमूर्तिने नमः महामूर्तिने नमः दीप्तमूर्तिने नमः हनेमूर्तिने नमः ओं अभ्याय नमः शतमूर्तिने नमः सनातन सदानन्दाय नमः मेघस्मिन् नगस्मिन् स्वायं कायं कस्मिन् मयस्मिन् मदस्मिन् नमः ओं पदयुत्तमाय नमः माधवाय नमः ओं भक्तवत्सलाय नमः स्वर्णमुद्धाय नमः हेमङ्ग महराङ्गाय नमः चन्दनाङ्गदिवीरकणे विष्माय नमः शून्याय नमः दाक्षिणे नमः अशलाय नमः हंसलाय नमः मानिदाय नमः मानदाय नमः मान्याय नमः लोकस्वामिने नमः लोककृते नमः सुमेशमेत्याय नमः ओं धन्याय नमः सत्यमेतराधर तेजोत्तराय नमः ओं सर्वप्रधाम्बराय नमः प्रक्राय नमः निक्राय नमः ओं व्यक्राय नमः नैकशृङ्गाय नमः गताकृजाय नमः ओं चतुर्मूर्तिये नमः चतुर्व्यूहाय नमः चतुर्गजाय नमः ओं चतुरात्मने नमः चतुर्बाहुने नमः चतुर्वेदविदे नमः ओं एकपदे नमः समात्म निरुक्ताय नमः ओं दुत्तराय नमः दुरतिक्रमाय नमः दुर्लभाय नमः दुर्गमाय नमः दुर्गाय नमः दुरावासाय नमः दुरादिक्ने नमः ओं स्वाङ्गाय नमः ओं लोकशालाय सुगन्ध दन्दवत्त निन्दकं महाकर्मणे नमः गतकर्मणे नमः ओं कृताङ्गोद्भवाय नमः सुन्दराय नमः सुन्दराय रत्ननाभाय नमः सुलोचनाय अर्घाय नमः वासुदेवाय शृङ्गिणे नमः जयन्ते सर्वज्ञेने नमः सर्वबिन्दवे अक्षोभ्याय नमः ओं सर्वबिन्दवे नमः अक्षोभ्याय नमः सर्वागीश्वरेश्वराय नमः महोग्रहात्मकृत महाकर्ताय महाबुधाय महानिधे नमः कुन्दाय नमः कुन्दराय नमः कुन्दाय नमः पर्जन्याय नमः भवनाय नमः अनिलाय नमः अमृतां सुभावाय नमः ओं सर्वज्ञाय नमः सर्वतोम सुलभाय नमः स्फुरताय नमः सत्याय नमः ओं सत्यकृत्याय नमः सत्यताम्नाय नमः लक्ष्योदराय नमः उदुम्बराय नमः ओं अश्वत्थाय नमः शाणादक्षाय नमः ओं सहस्राक्षाय नमः ओं सप्तदिभ्याय नमः सप्तैदशाय नमः सप्तवाहनाय नमः ओं अमूर्तिं नमः अनगाय नमः अचिद्याय नमः ओं भयकृते नमः भयनाशाय नमः मणवे नमः बृहदे नमः कृशाय नमः स्थूलाय नमः गुणप्रदाय नमः गुणाय नमः हदे नमः ओं अत्युदाय नमः स्वत्रदाय नमः स्वास्याय नमः प्राक्वंशाय नमः वंशवर्तनाय नमः ओं पारप्रदाय नमः गदीशाय नमः योगिने नमः ओं योगीशाय नमः सर्वकामाय नमः आश्रमाय नमः श्रमाय नमः ओं स्वर्णाय नमः वायुवाहनाय नमः धनुर्धराय नमः धनुर्वेदाय नमः दण्डाय नमः दवेत्रे नमः दमनाय नमः ओं अपराजिताय नमः सर्वसहाय नियत्रे नमः नियमाय नमः नमाय नमः ओं सत्त्ववेदाय नमः सात्विकाय नमः सत्याय नमः सत्यधर्मपराय नमः अभिप्रियाय नमः प्रियदाय नमः अर्काय नमः प्रकृते नमः प्रद्यवर्तनाय नमः ओं ज्योतिषाय नमः शुष्याय नमः सुतपजयाय नमः विपयाय नमः रवये नमः लोचनाय नमः सूर्याय नमः सवित्रे नमः ओं रविलोचनाय नमः ओं सुतपजयाय नमः भोक्त्रे नमः सुगुताय नमः ओं अक्र नैकजाय नमः अक्रजाय ननिर्विण्णाय सदां लोकाद सत्पुदाय सनातन सनातनाय कमले नमः ओं अभ्याय नमः स्वस्ति दाय नमः स्वस्ति कृते नमः स्वस्ति स्वस्ति विजय स्वस्ति नरोत्तम कुण्डलिने नमः चक्रे नमः विक्रमणे नमः ऊर्जितासनाय नमः सप्ताधिकाय नमः सप्तधाय नमः सुशीराय नमः सर्वरीराय अक्रुराय दक्षिणाय दक्षिणाय दक्षिणामराय नमः उत्तमाय नमः वितभयाय नमः पुण्यश्रवणकीर्तनाय नमः उत्तराय नमः दुष्कृते पुण्याय नमः दुष्प्रोपनाशनाय नमः वीरकणे नमः ओं रक्षणाय सप्तयोगजीवाय नमः पर्यावत आनन्दाय नमः आनन्दरूपाय नमः आनन्दश्रियाय नमः भयाभयाय नमः चतुरात्मने कबीरात्मने नमः विदिशाय नमः व्याधिशाय नमः दिशाय नमः ओं अनादयाय नमः भूर्भुवाय नमः ओं लक्ष्मी नमः ओं रुचिराङ्गाताय नमः शूराय नमः जनयाय जन्माद भीमाय भीमपराक्रमाय नमः ओं आधार निलयाय नमः दात्रेण पुष्पसाय पुजागराय नमः ओं ऊर्ध्वगाय नमः सप्तसाराय नमः ओं प्रणवाय नमः प्राणवाय नमः प्राणाय नमः प्राणनिलयाय नमः प्राणप्तेन प्राणदेव दत्ताय तत्त्व एकात्मजिनुमुद्र भूर्भुवस्त्रेन्तराय नमः सवित्राय नमः ओं प्रविदामहाय नमः यज्ञाय नमः यज्ञविनय नमः यज्ञपते नमः यज्ञाङ्गाय नमः ओं यज्ञयोग्याय नमः यज्ञकृते नमः यज्ञकृते यज्ञपजाय नमः यज्ञसाधनाय यज्ञान्ताय नमः यज्ञाय नमः अन्नाय नमः अन्नदाय नमः आत्मीय स्वयं जाताय नमः वैगानाय नमः सामगाय नमः ओं देवकी नन्दनाय नमः श्रेष्ठाय नमः सूर्यपावनाय संगम नन्दिने नमः चक्रिणे नमः साधकने नमः गदागमक्षोभ्याय नमः सर्वप्रणोदाय नमः ओं वनमालीगदेशाङ्गे शङ्गे शक्रीशनन्दगे श्रीमान् नारायण विष्णु वासुदेवो विरक्षतु। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रजाहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। கண்ணன்களினை மனமுடையீர் என்னும் திருநாமம் திண்ணம் நாரணமே சர்வம் நவநீதமயம் நவநீதகிருஷ்ணன் பூர்ணகடாட்சம் என்றும்.